सोमानं स्वरणं कृणुहि ब्रह्मणस्पते कक्षीवन्तं य औषिजः यो रेवान् यो अमी बहाव सुवित्पुष्टिवर्धनः स नस्य शक्तु यस्तुरः मा नः शंसो अररुषो धूर्तिः प्रणङ्मर्त्यस्य रक्षाणो ब्रह्मणस्पते सघा वीरो नरिष्यति यमिन्द्रो ब्रह्मणस्पतिः सोमो हिनोति मर्त्यम् त्वन्तं ब्रह्मणस्पते सोम इन्द्रश्च मर्त्यम् दक्षिणापात्वं हसः उत्तिष्ठ ब्रह्मणस्पते देवयन्तस्त्वेमहे उपप्रयन्तो मरुतः सुदानव इन्द्रप्रशूर्भवासच त्वामिद्धि सहसस्पुत्रमर्त्य उपब्रूते धने हिते सुवीर्यं मरुत आश्वश्व्यं दधीतयो वाचके प्रैतो ब्रह्मणस्पतिः प्रदेव्येतु सूनृता अच्छा वीरं नर्यं पङ्क्तिराधसं देवा यज्ञं नयन्तु नः यो बाघते ददाति सूनरं वसुसधत्ते अक्षीतिश्रवः तस्मायिलां सुवीरामाय जामहे सुप्रतूर्तिमनेहसं प्रनूनं ब्रह्मणस्पतिर्मन्त्रं वदत्युक्थ्यम् यस्मिन्निन्द्रो वरुणो मित्रो अर्यमा देवा ओकांसि चक्रिरे तमिद्वोचे मा विदथेषु शम्भुवं मन्त्रं देवा अनेहसम् इमां च वाचं प्रतिहर्यथा नरो विश्वे द्वामावो अश्नवत् को देवयन्तमश्नवज्जनं को वृक्तबर्हिषम् प्रप्रदाश्वान् पस्त्याभिरस्थितान् तर्वावत्क्षयन् दधे उपक्षत्रं वृञ्चितहन्ति राजाभिर्भये चित्सुक्षितिं दधे नास्य वर्ता न तरुता महाधने नार्भे अस्ति वज्रिणः हरिः ॐ